ఐదవ దశకము సుద్యుమ్న కథ, పొన్నాగవరాళి రాగము. జాతా సుతేళ మనుసప్తమస్య, జాతా సుతేళ మనుసప్తమస్య, సంప్రార్థితోనేన మునిర్వసిష్ఠః, సంప్రార్థితోనేన మునిర్వసిష్ఠః, శంభోః కటాక్షేణ సుతాం కుమారం, శంభోః కటాక్షేణ సుతాం కుమారం, చక్రే సకాలేన బభూవ రాజా, చక్రే సకాలేన బభూవ రాజా, జాతా సుతేళ మనుసప్తమస్య, సంప్రార్థితోనేన మునిర్వసిష్ఠః, శంభోః కటాక్షేణ సుతాం కుమారం, చక్రే సకాలేన బభూవ రాజా, జాతా సుతేళ మనుసప్తమస్య, సంప్రార్థితోనేన మునిర్వసిష్ఠః, శంభోః కటాక్షేణ సుతాం కుమారం, చక్రే సకాలేన బభూవ రాజా, సుద్యుమ్న నామా మృగయా విహారీ, సుద్యుమ్న నామా మృగయా విహారీ, గతో హయారూఢ ఇళావృతం సహ, గతో హయారూఢ ఇళావృతం సహ, స్త్రీత్వం పునః ప్రాప్య సుతం హిమాంశోః, స్త్రీత్వం పునః ప్రాప్య సుతం హిమాంశోః, వవ్రే పతిం పుత్రమసూత చైషా, వవ్రే పతిం పుత్రమసూత చైషా, సుద్యుమ్న నామా మృగయా విహారీ, గతో హయారూఢ ఇళావృతం సహ, స్త్రీత్వం పునః ప్రాప్య సుతం హిమాంశోః, వవ్రే పతిం పుత్రమసూత చైషా, సుద్యుమ్న నామా మృగయా విహారీ, గతో హయారూఢ ఇళావృతం సహ, స్త్రీత్వం పునః ప్రాప్య సుతం హిమాంశోః, వవ్రే పతిం పుత్రమసూత చైషా, న్యవేదయత్సా గురవే వసిష్ఠా, న్యవేదయత్సా గురవే వసిష్ఠా, యైషా కదాచిన్నిజ పుంస్త్వకామం, యైషా కదాచిన్నిజ పుంస్త్వకామం, తత్సాధనార్థం హరమేవ దధ్యౌ, తత్సాధనార్థం హరమేవ దధ్యౌ, మునిః ప్రసన్నస్తమువాచ శంభుః, మునిః ప్రసన్నస్తమువాచ శంభుః, న్యవేదయత్సా గురవే వసిష్ఠా, యైషా కదాచిన్నిజ పుంస్త్వకామం, తత్సాధనార్థం హరమేవ దధ్యౌ, మునిః ప్రసన్నస్తమువాచ శంభుః, ఇళావృతం మా పురుషః ప్రయాతు, ఇళావృతం మా పురుషః प्रयातु प्रयाति चेत् सोऽस्त्वबला तदैव प्रयाति चेत् सोऽस्त्वबला तदैव एवं मया निश्चितमेव सौम्य एवं मया निश्चितमेव सौम्य गौर्याः प्रसादाय भवान् प्रियो मे गौर्याः प्रसादाय भवान् प्रियो मे इळावृतं मा पुरुषः प्रयातु प्रयाति चेत् सोऽस्त्वबला तदैव एवं मया निश्चितमेव सौम्य गौर्याः प्रसादाय भवान् प्रियो मे इळावृतं मा पुरुषः प्रयातु प्रयाति चेत् सोऽस्त्वबला तदैव एवं मया निश्चितमेव सौम्य गौर्याः प्रसादाय भवान् प्रियो मे। न पक्षभेदोऽत्र ममास्ति गौरी भवान् सुतृप्तौ भवतां मदीयौ न पक्षभेदोऽत्र ममास्ति गौरी भवान् सुतृप्तौ भवतां मदीयौ इतः परं तस्य मनोरपत्यम् इतः परं तस्य मनोरपत्यं मासं पुमान् स्याद्वनिता च मासं मासं पुमान् स्याद्वनिता च मासं एवं शिवोक्तेन मनोरपत्यम् एवं शिवोक्तेन मनोरपत्यं लब्ध्वा च पुंस्त्वं धरणीं शशास लब्ध्वा च पुंस्त्वं धरणीं शशास स्त्रीत्वं च हर्म्येषु निनाय कालम् स्त्रीत्वं च हर्म्येषु निनाय कालं जनो न चैनं नृपमभ्यनन्दत् जनो न चैनं नृपमभ्यनन्दत् एवं शिवोक्तेन मनोरपत्यं लब्ध्वा च पुंस्त्वं धरणीं शशास स्त्रीत्वं च हर्म्येषु निनाय कालं जनो न चैनं नृपमभ्यनन्दत् एवं शिवोक्तेन मनोरपत्यं लब्ध्वा च पुंस्त्वं धरणीं शशास स्त्रीत्वं च हर्म्येषु निनाय कालं जनो न चैनं नृपमभ्यनन्दत्। पुरूरवस्यात्मसुतोऽर्पयित्वा पुरूरवस्यात्मसुतोऽर्पयित्वा राज्यं विरक्तो वनमेत्य भूपः राज्यं विरक्तो वनमेत्य भूपः श्रीनारदात् लब्धनवार्णमन्त्रो श्रीनारदात् लब्धनवार्णमन्त्रो भक्त्या सदध्यौ भवतारिणीं त्वां भक्त्या सदध्यौ भवतारिणीं त्वां पुरूरवस्यात्मसुतोऽर्पयित्वा। राज्यं विरक्तो वनमेत्य भूपः। श्रीनारदात् लब्धनवार्णमन्त्रो भक्त्या सदध्यौ भवतारिणीं त्वां पुरूरवस्यात्मसुतोऽर्पयित्वा राज्यं विरक्तो वनमेत्य भूपः। श्रीनारदात् लब्धनवार्णमन्त्रो भक्त्या सदध्यौ भवतारिणीं त्वां सिंहाधिरूढामरुणाब्जनेत्रां सिंहाधिरूढामरुणाब्जनेत्रां त्वां सुप्रसन्नामभिवीक्ष्य नत्वा त्वां सुप्रसन्नामभिवीक्ष्य नत्वा स्तुत्वा च भक्त्या स्थिरपुंस्त्वमेषा स्तुत्वा च भक्त्या स्थिरपुंस्त्वमेषा लेभेथ सायुज्यमवापचान्ते लेभेथ सायुज्यमवापचान्ते। सिंहाधिरूढामरुणाब्जनेत्रां त्वां सुप्रसन्नामभिवीक्ष्य नत्वा स्तुत्वा च भक्त्या स्थिरपुंस्त्वमेषा लेभेथ सायुज्यमवापचान्ते। सिंहाधिरूढामरुणाब्जनेत्रां त्वां सुप्रसन्नामभिवीक्ष्य नत्वा स्तुत्वा च भक्त्या स्थिरपुंस्त्वमेषा लेभेथ सायुज्यमवापचान्ते। शौर्यं न वीर्यं न च पौरुषं मे शौर्यं न वीर्यं न च पौरुषं मे नैवास्ति च स्त्री सहजा तितिक्षा नैवास्ति च स्त्री सहजा तितिक्षा। मूढो न जानाम्यशुभं शुभं च मूढो न जानाम्यशुभं शुभं च देयं त्वया मे शुभमेव मातः देयं त्वया मे शुभमेव मातः। शौर्यं न वीर्यं न च पौरुषं मे नैवास्ति च स्त्री सहजा तितिक्षा। मूढो न जानाम्यशुभं शुभं च देयं त्वया मे शुभमेव मातः। पश्यानि मातः प्रवरान् गुरुंस्ते पश्यानि मातः प्रवरान् गुरुंस्ते कारुण्यतो मां सुपथानयन्तु कारुण्यतो मां सुपथानयन्तु। सत्सङ्गसम्भावित चित्तवृत्तिः सत्सङ्गसम्भावित चित्तवृत्तिः भवानि ते देवि नमः प्रसीद भवानि ते देवि नमः प्रसीद। पश्यानि मातः प्रवरान् गुरुंस्ते कारुण्यतो मां सुपथानयन्तु। सत्सङ्गसम्भावितचित्तवृत्तिः भवानि ते देवि नमः प्रसीद। पश्यानि मातः प्रवरान् गुरुंस्ते। कारुण्यतो मां सुपथानयन्तु। सत्सङ्गसम्भावित चित्तवृत्तिः भवानि ते देवि नमः प्रसीद। नमस्ते जगच्चिन्त्यमानस्वरूपे। नमस्ते जगच्चिन्त्यमानस्वरूपे। नमस्ते महायोगिनि ज्ञानरूपे। नमस्ते महायोगिनि ज्ञानरूपे। नमस्ते नमस्ते सदानन्दरूपे। नमस्ते नमस्ते सदानन्दरूपे। नमस्ते नमस्ते सदानन्दरूपे। नमस्ते जगत्तारिणि त्राहि दुर्गे। नमस्ते जगत्तारिणि त्राहि दुर्गे। नमस्ते जगच्चिन्त्यमानस्वरूपे। नमस्ते महायोगिनि ज्ञानरूपे। नमस्ते नमस्ते सदानन्दरूपे। नमस्ते जगत्तारिणि त्राहि दुर्गे। नमस्ते जगच्चिन्त्यमानस्वरूपे। नमस्ते महायोगिनि ज्ञानरूपे। नमस्ते नमस्ते सदानन्दरूपे। नमस्ते जगत्तारिणि त्राहि दुर्गे। सर्वमङ्गलमाङ्गल्ये। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्धसाधिके। शिवे सर्वार्धसाधिके। शरण्ये त्र्यम्बके गौरी। शरण्ये त्र्यम्बके गौरी। नारायणी नमोऽस्तु ते। नारायणी नमोऽस्तु ते। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्धसाधिके। शरण्ये त्र्यम्बके गौरी। नारायणि नमोऽस्तु ते। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्धसाधिके। शरण्ये त्र्यम्बके गौरी। नारायणि नमोऽस्तु ते। जय आदिपराशक्ति की जय।